अस्तु। महोदय नमस्कारः महोदय। नमस्कारः। वयम् आरम्भं कुर्मः। ध्येयमन्त्रेण कक्षायाः आरम्भः भवति। प्रणामाः महोदय। प्रसाद महोदय नमस्ते, स्वागतं। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरं। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं। वन्दे संस्कृतमातरम्। इदानीम् अस्माकं पाठः प्रचलति णिच् प्रत्ययः इति विषये। गतकक्षायां मम माता देवता इति पाठं वयं पठितवन्तः। तत्र कतिचन उदाहरणानि दृष्टवन्तः। पठति, लिखति, गच्छति, वदति इति क्रियापदानि सामान्यक्रियां बोधयन्ति। यदि तामेव क्रियाम् अन्यः अन्यद्वारा कारयति अथवा अन्यः यथा करोति तथा प्रयत्नं करोति, प्रेरयति इति वयं वदामः, तत्र णिच् इति प्रत्ययः भवति। यथा पठति, छात्रः पठति। अध्यापकः पाठयति इत्यस्य अर्थः कः? अध्यापकः छात्रः यथा स्वयं पठितुं समर्थः भवति अथवा स्वयं पठति, प्रयत्नं करोति, तथा विभिन्नप्रयत्नान् करोति शिक्षकः। नाम छात्रपठनार्थं प्रेरकः अस्ति शिक्षकः। तत् पठति, पाठयति। गच्छति, पुत्रः शालां गच्छति, माता पुत्रं शालां गमयति। यथा पुत्रः शालां गच्छति तथा अल्पाहारं ददाति, दुग्धं ददाति। पठनेन प्रयोजनानि कानि, किमर्थं गन्तव्यं, किं किं करणीयम् इति माता प्रेरयति अथवा पिता तं प्रेरयति इति प्रेरणार्थे णिच् इति प्रत्ययः भवति इति वयं पठितवन्तः। ततः द्वितीयः विषयः, यः कोऽपि धातुः नाम परस्मैपदी वा भवतु आत्मनेपदी वा भवतु, णिच् प्रत्यययोजनानन्तरं परस्मैपदीरूपं तु प्राप्नोति एव। आत्मनेपदीरूपम् अपि भवति। नाम पठति, लिखति, गच्छति इति परस्मैपदी, णिच् अनन्तरमपि परस्मैपदी, समस्या नास्ति। पठति, पाठयति, लिखति, लेखयति, वदति, वादयति। किन्तु एधते आत्मनेपदी धातुः, किन्तु णिच् अनन्तरं एधयति, वर्धते, वर्धयति, वर्तते, वर्तयति, एवम् आत्मनेपदीरूपाणि सर्वेषां धातूनां भवन्ति। आत्मनेपदीरूपं क्वचित् भवति, क्वचित् न भवति। नाम केषाञ्चन धातूनां केवलं परस्मैपदीरूपं भवति, आत्मनेपदीरूपं न भवति। अतः सर्वेषां धातूनां णिच् प्रत्यये परस्मैपदीप्रयोगे दोषः एव न भवति। यतः सर्वेषां धातूनां परस्मैपदीरूपं वादयति, वर्धयति, एधयति, चालयति, पाठयति इति रूपाणि सन्ति। अतः समस्या एव न भवति इति ज्ञातवन्तः। अग्रे पठति इत्यत्र पठ् यथा धातुः, चालयति इत्यत्र चालि, चालि इति धातुः भवति। नाम पठति इति धातोः दशलकाराः यथा सन्ति तथा चालयति इत्यस्यापि दशलकाराः। चलति, चलतः, चलन्ति परस्मैपदी वर्तमानकालः। चालयति, चालयतः, चालयन्ति वर्तमानकालः। अचलत्, अचलताम्, अचलन् लङ्लकारः। अचालयत्, अचालयताम्, अचालयन् इति लङ्लकारः। एवं दशलकाराः अपि भवन्ति। क्त्वा, तुमुन्, ल्यप् इत्यादि प्रत्ययाः अपि भवन्ति। यथा चालयति, चालयित्वा, चालयति, चालयितुं, चालितवान्, चालितवती, चालितवत् इति
यथा सामान्यधातोः त्वा तुमुन् ल्यप् क्ता क्तवतु इति प्रत्ययाः सन्ति तव्य तनियर्, तथा अत्रापि पुनः प्रत्ययाः भवन्ति प्रेरणार्थे। इत्युक्ते एकः चलति तम् अन्यः चालयति, एकः चलितवान् एकः अन्यं चालितवान्, एकः चलित्वा गच्छति अन्यः तं चालयित्वा ग्रामं गमयति। एवं सर्वविधप्रत्ययाः भवन्ति इति वयं गतकक्षासु पठितवन्तः। इदानीम् अत्र उदाहरणपदं दृष्ट्वा वाक्यं दृष्ट्वा अन्यवाक्यनिर्माणं वयं करिष्यामः। यथा चलितुम् इति सामान्यधातुः, तुमुन् प्रत्ययः, तस्य रूपं चालयितुम् इति निजन्ते भवति। वाक्यं कथमस्ति? अहं द्विचक्रिकां चालयितुं शक्नोमि। अहं द्विचक्रिकां चालयितुं शक्नोमि इति चालयितुम् इति पदस्य वाक्यनिर्माणमस्ति। तथा लिखति लेखयति, लेखयति इत्यस्य वाक्यप्रयोगः करणीयः। यथा अध्यापिका छात्रेण गृहकार्यं लेखयति इति वाक्यं। तदनुसारं वयं क्रमशः एकैकहं नामानि पठामि, ते क्रमशः भवन्ति। हेमा भगिनी, बिभेति भाययति। आं महोदय। बिभेति भाययति, भाययति इत्यस्य वाक्యం భయపించడం కదండి. భయపడడం బిభేతి, భయపెట్టడం భాయయతి. భయపెట్టడం. చోరः గృహిణీం చురకయా భాయయతి. समीचीनम्, उत्तमं वाक्यं। चोरः गृहिणीं छुरिकया भाययति। सुन्दरं वाक्यं। प्रसाद महोदय, अतरत् अतरन् अतारयन्। सज्जनाः अस्मान् भवसागरम् अतारयन्। उत्तमम् उत्तमम्। अत्र तारयति इति शब्दस्य सामान्यतया अर्थद्वयमस्ति। एकं तु स्विम्मिङ्ग्, तरणम्, ఈత కొట్టడం इत्यपि अस्ति, दाटिंचडम् इत्यपि द्वितीयः अर्थः अस्ति। यथा नाविकः, नौकाचालकः, यात्रिकाः नदीं तारयति, इटु నుంచి అటు దాటించడం। एवमेव प्रसादमहोदयस्य अपि वाक्यमस्ति, सज्जनाः अस्मान् भवसागरात् अतारयन्, दाटिंचारु इति भूतकाले प्रयोगः। सुन्दरं वाक्यं। संध्या भगिनी, प्रवेशितवत्यः। प्रवेशितवत्यः छात्राः माता अत्र अर्थम् अवगच्छतु। प्रविष्टवत्यः इत्युक्ते प्रवेशिंचारु, बहुवचनं। प्रवेशितवत्यः అంటే ప్రవేశింప చేశారు। शिक्षिकाः छात्रान् विद्यालये प्रवेशितवत्यः। सुन्दरं। शिक्षिकाः छात्रान् विद्यालये प्रवेशितवत्यः इति भवति। सुन्दरम्। अग्रे कस्तूरी महोदये। नमस्कारः महोदय। कृत्वा कारयित्वा। अहं अहं ఏం చెప్పాలి, అహం ఉదకం కృత్వా इत्युक्ते చేసి, తయారు చేసి మమ పుత్రేణ సహ कारयित्वा। नमस्कारः गच्छति। गायत्री महोदय सम्यक्। पुनः वदतु एकवारं कस्तूरी महोदय। अहं उदकं कृत्वा मम पुत्रेण सह कारयित्वा अन्यं व्यञ्जनं
व्यजनं कारयित्वा देवालयं गच्छति गच्छावः। इतोपि द्वितीयवाक्यं सरलं वदामि। पुत्रः गृहकार्यं कृत्वा विद्यालयं गच्छति। भवती किं करोति? अहं महोदय मल्लि చెప్పండి। भवत्याः पुत्रः गृहकार्यं कृत्वा विद्यालयं गच्छति। एतस्य प्रेरणावाक्यं वदतु। अहं पुत्रेण अहं पुत्रेण गृहकार्यं कारयित्वा विद्यालयं गच्छति। भवती गच्छति वा प्रेषयति वा? भवती विद्यालयं प्रेषयामि। सुन्दरं वाक्यं। पुत्रेण गृहकार्यं कारयित्वा विद्यालयं प्रेषयामि। एवं सम्यक् भवति। अनन्तरं श्रीदेवी भगिनी। आं महोदय। हसितवन्तः हासितवन्तः विदूषकः जनाः जनान् स्व अभिनयेन हासितवन्तः। सम्यक्। विदूषकाः किं कुर्वन्ति? हासयन्ति अस्मान्। तदेव विदूषकाः बहुवचने स्व अभिनयेन अस्मान् अथवा जनान् हासितवन्तः। एवं वाक्यानि भवन्ति। अतः किञ्चित् महोदय पुटसङ्ख्या पुटसङ्ख्या अस्ति 78 78। श्रीदेवी भगिनी अवगतवती खलु? एकवारं वदतु महोदय। विदूषकाः स्व अभिनयेन जनान् हासितवन्तः अथवा अस्मान् मनल्नि हासितवन्तः इत्यपि शक्यते। अस्तु महोदय। समीचीनम्। अग्रे षष्ठपाठे सप्तमाभ्यासः। यथोदाहरणं निजन्तप्रयोगं कृत्वा द्वितीयवाक्यं पूरयत। प्रथमवाक्ये तस्य रूपं किम् इति दृष्ट्वा तस्य निजन्तवाक्यं वदामः। शिष्याः पठन्ति, अहं शिष्यान् पाठयामि। द्वितीयमपि वाक्यं वदामि अहं। वृक्षात् फलं पतति, सः वृक्षात् फलं पातयति। सुन्दरम्। अग्रे वरलक्ष्मी महोदये तृतीयं वाक्यं। रमेशः पुस्तकं ददाति। रमेशः पुस्तकं दापयति। न उमेशः पुस्तकं ददाति। पिता पुस्तकं पिता पुस्तकं दापयति। उमेशेन पुस्तकं दापयति। उमेशेन ददाति उमेशः एव इच्छेది उमेशुडे। उमेशः చేసే వ్యక్తి తండ్రి। एवं वाक्यं भवति। प्रथमवाक्यं कर्ता क्रिया तथैव भवति, किन्तु निजन्ते पिता उमेशेन पुस्तकं दापयति इति वाक्यम्। उमेशः कर्ता अस्ति एव, किन्तु उमेशद्वारा इत्यर्थः भवति। रमणम्मा महोदय वदतु अग्रिमं वाक्यं। राकेशः कार्यं करोति। राकेशः कार्यं करोति, पिता राकेशेन कार्यं कारयति। सुन्दरम्। अन्नपूर्णा भगिनी। अन्नपूर्णा भगिनी। अस्तु। सन्ध्या भगिनी। महोदय अन्नपूर्णा भगिनी। सेवकः वस्तूनि आनयति। सेवकः वस्तूनि आनयति। నయతి అని చెప్పాలి కదా మహోదయ? అప్పుడు నయతి ఇది సామాన్యం, ఆనయతి సామాన్యం, ఆనాయయతి తెప్పిస్తాడు. అప్పుడు స్వామి వస్తువుని సేవకేన ఆనాయయతి. సేవకేన ఆనాయయతి. నయతి నయయతి నాయయతి आनयति आनाययति एवं भवति। सर्वे आवश्यकं चेत् लिखन्तु।
आ इति उपसर्गः। आम् अस्तु महोदय। अस्तु अग्रे सन्ध्या भगिनी। महोदय अश्वौ रथं वहतः सारथिः अश्वौ रथं वाहयतः। सारथिः कति जनाः सन्ति? वाहयति। सारथिः एकः एव। प्रथमवाक्ये अश्वौ द्वौ अतः वहतः द्विवचनं, द्वितीयवाक्ये सारथिः एकः अतः क्रियापदम् एकवचने भवति। सारथिः अश्वौ रथं वाहयति इत्येव भवति, वाहयतः इति न भवति। कारणं कर्ता प्रथमवाक्ये द्वौ, द्वितीयवाक्ये एकः एव अस्ति। एकः एव। सत्यं। भानुभगिनी, भानुमती भगिनी। गणेशः गणेशः महाभारतम् अलिखत्। व्यासः गणेशेन महाभारतम् अलिखेयत्। लिखति अलेखयत् लिखति इत्यस्य भूतकाले किं निच् किं भवति? लेखयति। तस्य भूतकाले लेखयत्। अलेखयत्। गणेशः महाभारतम् अलिखत् सामान्यं वाक्यं। व्यासः गणेशेन महाभारतम् अलेखयत् इति भवति। वैष्णवी भगिनी। महोदय नमस्कारः। जनाः तरितुम् उद्युक्ताः, नाविकाः जनान् तारयितुम् उद्युक्ताः। समीचीनं। जनाः तरितुम् उद्युक्ताः, नदीनि दाटडानिकि इत्यर्थः। नाविकः किं कुर्वन् अस्ति? जनान् तारयितुम् उद्युक्तः। अत्रापि एकः कर्ता अस्ति। कृष्णमहोदय अष्टमवाक्यं पत्रं तत्रैव तिष्ठति। आं महोदय श्रूयते वा महोदय? श्रूयते, वदतु। पत्रं तत्रैव तिष्ठति, अनुजः पत्रं तत्रैव स्थापयति। समीचीनम्। अनुजः पत्रं तत्रैव स्थापयति। कुमारी महोदये अग्रिमं वाक्यं, नवमं वाक्यं। अहं शालां प्राप्नोमि, माता मां शालां प्रापयामि। प्रापयति। सुन्दरं। माता प्रापयति। माता मां शालां प्रापयति। सुन्दरं प्रापयति। गीता भगिनी दशमं वाक्यं। सेविका कार्यं करोति, गृहस्वामिनी सेविकया कार्यं कारयति। सुन्दरम्, उत्तमं वाक्यम्। अत्र भगवद्गीतायाः वाक्यानि सन्ति, तदाधारेण किञ्चित् वयम् अभ्यासं कुर्मः। अधः दत्तान् श्लोकांशान् पठता तत्र स्थितैः निजन्तरूपैः रिक्तस्थलानि पूरयत। सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत। अत्र निच् अस्ति, स्थापय। लोट्लकारस्य मध्यमपुरुषं गच्छ, पठ, लिख इव स्थापय। अच्युत सेनयोः उभयोः मध्ये मे रथं स्थापय इति वाक्यं। द्वितीयं वाक्यं न च एनं क्लेदयन्ति आपः। आपः एनम् आत्मनु न क्लेदयन्ति इति निजन्तम्। अग्रिमवाक्यं श्रीवल्ली भगिनी। महोदय न चैनं शोषयति मारुतः, मारुतः एनं न शोषयति। समीचीनं। शोषयति क्रियापदम्। अत्र सुष्यति इति सामान्यं, शोषयति निच्। ఎండిపోవడం, ఎండపెట్టడం एवं। क्लेदयति, क्लिद्यते इति सामान्यं, तडवडं। क्लेदयति, तडपटम् एवम् अनयोः भेदः। वैष्णवी भगिनी वदतु, भवत्याः प्रश्नः अस्ति वा?
महोदय स्थापय इत्यत्र महोदय लोट् लकार तिष्ठ मध्यमपुरुष एकवचनं निजन्तरूपे स्थापय इति आगच्छति वा महोदय? सत्यं स्थापयतु स्थापयतां स्थापयन्तु स्थापय पठ लिख इव स्थापय यथा पठति पठ स्थापयति स्थापय तथा रूपम्। धन्यवादः महोदय शोषय उत्तमं शुद्धं वा? శోషయ లోట్లకారः చేత్ ఆజ్ఞ స్థాపయ అనేటువంటిది ఆజ్ఞార్థంలో ఉంది కాబట్టి ఇక్కడ ఆపు అని కృష్ణుణ్ణి చెప్పాడు అర్జునుడు కాబట్టి అక్కడ లోట్లకారం వచ్చింది. ఇక్కడ ఎండపెట్టదు ఎండేట్లుగా చేయదు అని వర్తమాన కాలార్థంలో ఉంది. తత్రాపేది భవతి లోట్ ఇచ్చేది శోషయ వస్త్రాన్ని శోషయతు ప్రథమ పురుషే వస్త్రాన్ని శోషయ మధ్యమ పురుషే ఏకవచనే శక్యతే. నీరజా భగిని అగ్రిమం తృతీయం వాక్యం. नमस्कारः महोदय. నమస్కారः. न शोषयति मारुतः. समाप्तम्. अग्रिमं वाक्यं तृतीयं. तृतीयं तत्किं कर्मणि घोरे मां नियोजयसि केशव. केशव तत्किं घोरे कर्मणि मां नियोजयसि. नियोजयसि मध्यमपुरुषे एकवचनं नियोजयति नियोजयसि उत्तमं समीचीनं. अग्रे पुनः एतावता सर्वेषाम् एकैकः आवृत्तिः एकैका आवृत्तिः समाप्ता. अग्रे अन्नपूर्णा भगिनी चतुर्थं वाक्यं. अन्नपूर्णा भगिनी अस्ति? आं महोदय. आम्. व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे. व्यामिश्रेण इव वाक्येन मे बुद्धिं मोहयसि मोहयसि. नाम उत्तमवाक्यानि उक्त्वा युद्धं कर्तुं मम मनः नास्ति किन्तु मम बुद्धिं भवान् एतत् करोतु राज्यं प्राप्नोति इत्यादि वाक्यानि उक्त्वा पुनः घोरकर्मणि युद्धं सर्वेषां संहारम् इत्यादि वाक्येषु మోహయసి అంటే వాటిలలో మోహము కలిగేట్లుగా చేయుచున్నావు ఇది వాక్యార్థం. ఇవ అలా ఉన్నాయి నీ వ్యవహారము ఇది వదన్నసి సహ. గీతా భగిని అగ్రిమం వాక్యం. महोदय व्यामिश्रेणेन व्यामिश्रेण इति एकवारं द्रष्टव्यमस्ति. एकवारं गीतां पठन्तु. यदि सन्देहः अस्ति अग्रिमकक्षायाम् अहं सूचयिष्यामि. तद् वाक्यम् एकवारं पठनीयमस्ति. श्लोकः मया कन्फ्यूजिङ्ग् इति अर्थः व्यामिश्रेणः इव. अच्छा मिक्स्ड् एवं वा? अस्तु. अग्रे गीता भगिनी. ఏంటి మహోదయం మీనింగ్ అన్నారు? కన్ఫ్యూజ్ చేసేటువంటి వాక్యాలు అనే అర్థంలో చెప్తున్నారు. కౌరం భగవద్గీతం పఠామः తత్ర అర్థం అవగచ్చం. ఇది నా అవగచ్చంతే అగ్రిమ కక్షాయాం పృచ్ఛామి. గీతా భగిని. అత్ర విద్యుత్ గత నా దృశ్యతే. అస్తు చింతా నాస్తి. కుమారి భగిని అగ్రిమ వాక్యం. గీతా భగిని పుస్తకం నాస్తి వా? 78 पेज् नम्बर् एकवारं पश्यतु. कुमारी भगिनी वदतु. महोदय एवं प्रवर्तितं चक्रं नानुवर्तयति यः. एवं यः एवं प्रवर्तितं चक्रम् इह न अनुवर्तयति. यः एवं प्रवर्तितं चक्रम् इह ఇక్కడ न अनुवर्तयति इति वाक्यं. सुन्दरम्. अग्रे कृष्णमहोदय षष्ठं वाक्यं. न बुद्धिभेदं जनयेद् अज्ञानां कर्मसङ्गिनाम्. अज्ञानां कर्मसङ्गिनां बुद्धिभेदं न जनयेत्. न जनयेत्. अत्र कः लकारः अस्ति? जनयति. न जनयेत्. ज्ञानयेत् అవుతుందా మహోదయ? जनयेत् भवेत् इव विधि लिङ् लकारः.
जनयेत् शुद्धं न अस्ति वा महोदय? शुद्धमस्ति, कः लकारः इति अहं पृच्छामि। जनयेत् विधिलिङ्गलकारः। विधिलिङ्गलकारः। अग्रे भानुभगिनी, सप्तमं वाक्यम्। जोषयेत् सर्वकर्माणि विद्वान् युक्त समाचरन्, विद्वान् युक्त समाचरन् सर्वकर्माणि जोषयेत्। జోషయేత్. ఏతది షష్టం సప్తమం 6, 7, 2 కూడా ఒకే శ్లోకంలో భాగము. మనం ఇంతకు ముందర 5వ పాఠంలోనో 4వ పాఠంలోనో ఈ శ్లోకం చదువుకున్నాం. న బుద్ధిభేదం జనయేద్ అజ్ఞానాం కర్మసంజ్ఞానాం జోషయేత్ సర్వకర్మాణి విద్వాన్ యుక్తః సమాచరన్ इति శ్లోకం తత్ర పఠితవంతः. భావः एवमस्ति, लोके केचन अज्ञानिनः सन्ति, ज्ञानं नास्ति इत्युक्ते मूर्खः इति न, किं युक्तं किम् अयुक्तमिति सम्यक् न जानन्ति, शास्त्रं न जानन्ति. किं कुर्वन्ति? उत्तमकार्याणि कुर्वन्तः भवन्ति, यथा परोपकारः इत्यादि. तादृशसन्दर्भे ते कर्मसंज्ञिनः सन्ति, कर्माचरणे रताः सन्ति. तेषां समीपं गत्वा, अरे भवान् एतत् कार्यं किमर्थं करोति, भगवद्ध्यानं करोतु, प्राणायामं करोतु, योगासनं करोतु, तेन मोक्षः एतेन मोक्षः इति ये न जानन्ति, किन्तु कार्याणि कुर्वन्तः सन्ति, కర్మను ఆచరిస్తూ ఉన్నారు. వారికి ఏది సరైనదో ఏది కరెక్ట్ కాదో తెలియదు, అయినా కూడా చేస్తున్నప్పుడు ఇది సరైనది కాదు ఇది సరైనది కాదు అని మనము తెలివైన వాళ్ళం ఏం చేస్తాము? ప్రతి వాళ్ళు సలహా ఇస్తుంటారు, ఉచిత సలహా. ఏవం కృత్వా తేషాం బుద్ధిభేదం న జనయేత్, వారిలో వేరువేరు బుద్ధులను తెలియచేయకూడదు. కిం కుర్యాద్ విద్వాన్ పండితః యుక్తః సమాచరన్ సర్వం జ్ఞాత్వా సర్వకర్మాణి కర్మ సిద్ధాంతం నత్యయేత్ తాన్ ప్రేరయేత్. భవాన్ ఉత్తమం కార్యం కుర్వన్ అస్తి, అత్ర ఏవం కరోతు ఇది తాన్ ప్రేరయేత్. కర్మ త్యాగం కరోతు, ఏతద్ న కరోతు, భవాన్ దానం కరు చేత్ మోక్షः, భవాన్ శాస్త్రం పఠతి చేత్ మోక్షः, భవాన్ ఏతత్ కరో చేత్ మోక్షः ఇది తేషాం వారికి కన్ఫ్యూజ్ చేయకూడదు. తేన కిం భవతి, యత్ కార్యం సమ్యక్ కుర్వంతः సంతి, పరోపకారः, అధ్యయనం అధ్యాపనం ఇది కర్మసిద్ధాంతే ये सन्ति, तत्र वयं बुद्धिभेदं जनयामः चेत् ते स्वकार्यं त्यक्त्वा अन्यत्र गच्छन्ति. यथा इदानीं लोके वयं पश्यामः, उत्तम आचारवन्तः सन्ति, धर्मपरायणाः सन्ति, यज्ञयागादिकं कुर्वन्ति, पूजापाठादिकं कुर्वन्ति, प्रतिदिनं मन्दिरं गच्छन्ति, भिन्नभिन्नकार्याणि कुर्वन्ति, किन्तु सर्वाणि कार्याणि उत्तमानि सन्ति. वयं किं कुर्मः, एतत् करोति चेत् मोक्षः, एतत् न करोति चेत् मोक्षः, एवं भिन्नभिन्नसमस्याः वयम् उत्पादयामः चेत् ते समस्यायां पतिताः भवन्ति, कार्यमग्रे न करिष्यन्ति. तेनैव कारणेन इदानीं मतपरिवर्तनं भवतु अथवा व्यवहारपरिवर्तनं भवतु, चिन्तनपरिवर्तनं भवतु, तत्र कारणं किं, किं योग्यं किम् अयोग्यमिति तेषां मानसिकबुद्धिभेदं वयं जानयन्तः स्मः. ఎవరైతే సరైన పని చేస్తూ ఉన్నారో ఒక పని, తత్ర తస్య మార్గదర్శనం కృత్వా అగ్రే నయేమ ఇది తత్ర భావः. న బుద్ధిభేదం జనయేత్ అజ్ఞానాం కర్మసంగం, ఇది కరెక్ట్ కాదని మనలోనే ఒక 100 దారులు చూపించడం వల్ల ఏది సరైందో ఏది సరైనది కాదో తెలియక అన్యధర్మ స్వీకరణం కుర్వంతः సంతి. తత్ర కారణమేతదేవ, శతం జనాः పండితాः భవంతి, శతమార్గాన్ వదంతి, किन्तु सः उत्तमं कार्यं कुर्वन् अस्ति, तद् वयं न पश्यामः, स्वकीयं मतं सर्वं तेषाम् उपरि बलात् आलोपयामः. तेन सह किं करणीयमिति न जानाति, अन्यधर्ममतावलम्बिनः भवन्ति इत्यादि समस्याः अत्र न करणीयमिति कृष्णः साक्षात् वदन् अस्ति. यः उत्तमं कार्यं कुर्वन् अस्ति, ज्ञानी नास्ति, किन्तु कर्मसङ्गी, कर्मकार्यं कर्मसिद्धान्तं कुर्वन् अस्ति, तस्य उत्तममार्गदर्शनं कृत्वा सर्वकर्माणि समाचरेत् इति कृष्णः वदति. अग्रे अहं वदामि। गीता भगिनी वदति इदानीं। तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत्, तान् अकृत्स्नविदः मन्दान् कृत्स्नवित् न विचालयेत्. कृत्स्नम् इत्युक्ते समस्तम्, अकृत्स्नविदः इत्युक्ते
సమస్తం ఏ న జానంతి తాన్ మందాన్ కృత్స్నవిత్ సర్వం యః జానాతి సహ తాన్ న విచాలయేత్. సంబంధः अस्ति తత్రైవ. చాలయేత్ ఇత్యుక్తే నడిపించాలి, విచాలయేత్ అంటే దారి తప్పించకూడదు. తెలివైన వాడు ఏం చేయాలి? తెలివైన వాడికి మంచి దారి చూపించి వెళ్ళాలి, ముందరికి తీసుకువెళ్ళాలి. కానీ లోకంలో ఏం జరుగుతుంది? తెలియని వాడికి వేరే 100 దారులు చూపించి వాడిని ఇంకా కన్ఫ్యూజ్ చేస్తున్నాం. అలా చేయకూడదు అంటాడు. తాన్ అకృత్స్నవిద, తెలియని వారికి కృత్స్నవిత్ తెలిసిన వాడు నా విచాలయేత్, వారిని సందేహంలో పడేయకూడదు. చాలయేత్ నతు విచాలయేత్, వి ఉపసర్గస్య అర్థः సహ అస్తి, వారిని సందేహంలో పడేయకూడదు ఇత్యర్థ. మహోదయ కృత్స్నవిత్ రూపం మహోదయ తద్ పఠత్ లిఖత్ ఇది శత్రు అస్తి ఖలు తాదృశరూపం భవతి. కృత్స్నవిత్ క్షమ్యతాం, మరుత్ మరుతౌ మరుతః, మరుత్ శబ్దవత్. కృత్స్నవిత్ కృత్స్నవితౌ కృత్స్నవిదః, మరుత్ మరుతౌ మరుతః ఇవ భవతి రూపాణి. కృత్స్నం ఇత్యుక్తే సమస్తం, వేత్తి జానాతి అన్నీ తెలిసినవాడు కృత్స్నవిత్. అకృత్స్నవిత్ ఇత్యుక్తే తెలియని వాడు ఇత్యర్థ. భాను భగిని అగ్రిమవాక్యం వదతి వా? భాను భగిని వదతు. తేషాం ఆదిత్యవత్ జ్ఞానం ప్రకాశయతి తత్పరం. తేషాం ఆదిత్యవత్ జ్ఞానం తత్పరం ప్రకాశయతి. ఆదిత్యవత్, ఆదిత్యः యదా అస్మాన్ ప్రకాశయతి, సూర్యः స్వయం ప్రకాశయతి ఇతి భావः భిన్నः. సూర్యः కిం కరోతి? అస్మాన్ ప్రకాశయతి, మనల్ని వేరే వాళ్ళకు కనపడే విధంగా చూస్తాడు. రాత్రిపూట మనం వేరే వాళ్ళకి కనపడడం చీకట్లో, ఎందుకని? వెలుగు లేకపోవడం వల్ల. వెలుగు ఉన్నట్లయితే మనము చూడగలగడం అనేది తర్వాత విషయం, మనము వేరొకరికి కనపడతాం. ప్రకాశస్య సహ గుణः. ప్రకాశः కిం కరోతి? దర్శయతి ఇది న, అన్యాన్నపి దర్శయతి, వేరే మనకు కనపడేట్లుగా చేసేదే ప్రకాశం. నతు వయం ద్రష్టుం శక్నుమః ఇది వయం చింతయామः. న, ప్రకాశः మనల్ని వేరే వాళ్ళకు కనపడేట్లుగా చేస్తుంది, వేరే పదార్థాలు కూడా మనకు కనపడేట్లుగా చేసేటువంటి గుణం ప్రకాశానికి ఉన్నది. తథా ఆదిత్యः ఇవ సూర్యः ఇవ జ్ఞానం, సూర్యుని వలె జ్ఞానము తత్పరం ప్రకాశయతి, వేరే వారిని కనపడేట్లుగా చూస్తుంది. మన యొక్క జ్ఞానము వేరే వాడిలో ఉండేటువంటి కౌశలాలు గుణాలను మనకు కనపడేట్లుగా చేస్తుంది, మన యొక్క జ్ఞానము. ఇది వరకు సంధ్యా భగిని. మహోదయ ఉద్ధరేదాత్మనాత్మానం నాత్మానం అవసాదయేత్. అవసాదయేత్. ఆత్మన ఆత్మానం ఉద్ధరేత్, ఆత్మానం న అవసాదయేత్. అవసాదయేత్ ద అల్పప్రాణం ఉత్తమం. అస్మాకం ఆత్మానం అస్మాకం ఆత్మన ఉద్ధరేత్, మనల్ని మనమే ఉద్ధరించుకోవాలి. ఆత్మానం న అవసాదయేత్, క్షీణించే విధంగా లేదు, నశించే విధంగా లేదు, హీనస్థితిని పొందే విధంగా చేయకూడదు. ఇది వాక్యానం అర్థ. ఏతాన్ శ్లోకాన్ అథవా ఏతాని వాక్యాని భగవద్గీతాయాः మూలే వయం పఠామः. తస్య కించిత్ వ్యాఖ్యానమపి సామాన్య అర్థः జ్ఞాతవ్యः, శబ్దశః అర్థः జ్ఞాతవ్యः. అంటే అక్కడ ఉన్న పదం, ఒక్కొక్క పదానికి ఏ పదానికి ఏ అర్థం అనేది తెలుసుకోవాలి. కారణం వ్యాఖ్యాకారాः బహువిధ వ్యాఖ్యాన్ కుర్వంతి. తు శాబ్దికः అర్థः కः, ఒక్కొక్క శబ్దానికి ఒక్కొక్క అర్థం ఏమిటి అనేది మనకు తెలిస్తే వాస్తవిక అర్థజ్ఞానే వయం తత్పరాः భవిష్యామः. అస్తు, ఇదాनीं నవమः అభ్యాసः. ఏతస్య పాఠస్య ఆదౌ దత్తం మమ మాతా దేవతా ఇతి గీతం పునః పఠత. మాతా కిం కిం కరోతి ఇతి ఉచితైః క్రియాపదైః రిక్తస్థలాని పూరయత. దుగ్ధం కిం కరోతి మాతా, సర్వే వక్తుం శక్నోతి. ఇదాनीं నామ్నా నాస్తి. దుగ్ధం భక్తం అన్నం నిత్యం చిత్తం సాయంకాలే శ్లోకం రాత్రౌ
स्वापयति रात्रौ अन्त्यो स्वापयति निद्रा स्वापयति मधु मधु मधुरं गीतं सुन्दर अस्तु गीतं गीतं गापयति मधु मधु मधुरं गीतं गायति इति श्लोके अस्ति तत्र निच् नास्ति स्वयं गायति माता वैष्णवी भगिनी वदतु అవసాదయేత్ అంటే ఏమన్నారు మహోదయ? అవసాదయతి ఇత్యుక్తే అవ అనేది ఉపసర్గ, సాధయతి అంటే మనల్ని పెంచుకోవడం, గొప్పవారిగా చేసుకోవడం. అవసాదయతి అంటే మనల్ని తగ్గించుకోవడం, అదే హీనస్థితికి పొందడం, ఏమో అర్థ దుస్థితిని చేర్చడం ఇత్యర్థ. इदानीं गीता एव माता इति पाठं पठामः. एतावत्पर्यन्तं यत् पठितवन्तः तत्र कस्यापि प्रश्नः अस्ति? महोदय गायति तस्य निजन्तं किं भवति वा महोदय? गापयति. गापयति. ददाति, दापयति, गायति, गापयति. तत्र पकारः आगच्छति. गीता एव माता इति पाठः. माता सर्वदा अस्माकं सर्वस्वं विशिष्य शैशवे. अस्माकं जीवने सर्वस्वं किम्? अस्माकं माता. निद्रा उत्थापनतः आरभ्य पुनः निद्रापर्यन्तं सर्वकार्याणि माता करोति. भोजनं करोति, दुग्धं ददाति, क्रीडयति, लालयति, गापयति, सर्वविधकार्याणि करोति. आजीवनम् अस्माकं सर्वस्वं माता एव भवति. समस्तं सर्वस्वं समस्तम् इत्युक्ते एकमेव. विशिष्य शैशवे इत्युक्ते षड्वर्षपर्यन्तम् इति चिन्तयन्तु. शैशवकालः 5 वर्षपर्यन्तम् अथवा 6 वर्षपर्यन्तम् अस्माकं सर्वविधापेक्षां माता एव पूरयति. सा हि तदा अस्मान् लालयति, पालयति, भोजयति, बोधयति, सर्वमपि करोति. सा एव प्रथमः गुरुः, सा एव देवता च. उपनिषदि अपि बोधयति, उपनिषत् अपि अस्मान् बोधयति. किं? मातृदेवो भव इति. तत्र वाक्येषु मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव, अतिथिदेवो भव इति उपनिषद्वाक्यं. प्रथमं मातृदेवो भव, अनन्तरं पितृदेवो भव, अनन्तरम् आचार्यः आगच्छति, अनन्तरं लोके विद्यमानाः सर्वेपि. यदा जनाः प्रौढाः, ज्येष्ठाः, सुसंस्कृताश्च, कल्चर्ड् इति वयं वक्तुं शक्नुमः, अथवा वर्धन्ते, तदा तेषु केषाञ्चित् चिन्तनम् उन्नतं भवति. किञ्चित् इतोपि तेषां मातृस्थाने किञ्चित् इतोपि विकासः भवति. यथा वन्दे मातरम् इत्यस्मिन् पाठे स्वातन्त्र्यसङ्ग्रामयोधस्य नानासाहेबस्य पुत्र्याः मैनायाः च. पुत्री अपि देशनिमित्तं भवान् गच्छतु, अहं भवता सह भवामि इति उक्तवती. नानासाहेब् महोदयः अपि पुत्रीं त्यक्त्वा अपि देशभक्तः भवितुम् इच्छति. तथा वयं ज्येष्ठः మనం మనసు పెరుగుతున్న కొద్దీ చింతనం కూడా పెరుగుతూ ఉంటుంది. తత్ సర్వేషాం న భవతి, కేషాంచిత్ ఇది శబ్దः. కొంతమందికి, జాగ్రత్తగా పశ్యంతు లేఖకः కథం లిఖతి, కేషాంచిత్ కొంతమందికి చింతనం ఉన్నతం భవతి. యథా నానాసాహెబ్ అనంతరం మైనా. దేశభక్తానాం తాదృశానాం వీరాణాం చింతనం రాష్ట్రహితస్య ఏవ, రాష్ట్రం ఏవ తేషాం మాత. పశ్యంతు, देशभक्ताः ये सन् स्वातन्त्र्यनिमित्तं स्वजीवनं, स्वप्राणान्, स्वधनं च त्यक्तवन्तः. तेषां लक्ष्यमेकमेव, राष्ट्रस्य हितं. तेषां बुद्धौ राष्ट्रम् एव माता, भारतमाता इति वदन्ति. यथा मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव, तथा देशभक्तानां तेषां मन्त्रः भवति राष्ट्रदेवो भव. अस्मासु अपि केचन महात्मानः सन्ति. इदानीं वयम् अस्माकं पुरतः एव शतशः जनान् वयं द्रष्टुं शक्नुमः, ये देशभक्तिनिमित्तं, देशस्य निमित्तं
भारतस्वातन्त्र्यनिमित्तं स्वप्राणान् त्यक्तवन्तः। तादृशाः बहवः सन्ति। तेषां चिन्तनं ततोपि उन्नतम्, इतोपि उन्नतमपि भवति। ते समग्रस्य विश्वस्य हितं चिन्तयन्ति। नाम देशस्य निमित्तं केचन प्राणान् त्यक्तवन्तः। इतोपि केचन महापुरुषाः सन्ति। ते किं चिन्तयन्ति? विश्वमेव तेषां कुटुम्बं। यथा वसुधैव कुटुम्बकम् इति वाक्यमस्ति। वसुधा इत्युक्ते भूमिः। मम गृहं किं? सम्पूर्ण वसुधा भूमिः। नाम अमेरिकाजनाः, चैनाजनाः इति भेदः नास्ति, सर्वेपि मम परिवारजनाः इति भावना भवति। अतः एव वयं भारतीयाः किं वदामः? सर्वे भद्राणि पश्यन्तु, सर्वे जनाः भद्राणि पश्यन्तु, मङ्गलम् एव पश्यन्तु। भारतीयाः पश्यन्तु, आन्ध्रप्रदेशीयाः पश्यन्तु, तिरुपतिजनाः पश्यन्तु, मम गृहजनाः पश्यन्तु, मम बान्धवाः पश्यन्तु इति न। अस्माकं भावः अस्ति लोके ये केपि सन्ति ते सर्वेपि शान्तिं प्राप्नुवन्तु, सर्वे भद्राणि पश्यन्तु, कश्चिदपि दुःखभाक् न भवेत्। दुःखं भुङ्क्ते इत्यर्थः, दुःखभाग् दुःखी इत्यर्थः। दुःखभाग् इति शब्दस्य दुःखी न भवेत्, మా ఇత్యుక్తే న ఇత్యర్థः। లోకంలో ఎవరు కూడా దుఃఖాన్ని పొందకూడదు ఇది భావన భవతి। కేషాం ये विश्वस्य चिन्तनं कुर्वन्ति। अतः ते किं वदन्ति? वसुधा एव कुटुम्बकम् इति भावना भवति तेषाम्। अग्रे वदति महात्मा गान्धी भगवद्गीतां न केवलं स्वस्य माता इति, अपि तु जगतः माता इति मन्यते स्म। भगवद्गीता विषये तदीयाः विचाराः अथः उद्धृताः सन्ति, तान् पठता अथः सन्ति, पठन्तु, एकवारं पठामः। भगवद्गीता विश्वस्य माता अस्ति। यदि कोऽपि तां श्रद्धया उपैति तर्हि सा तं नूनम् अनुगृह्णाति। यथा वयं देवं कमपि समीपं गत्वा उपएति उपेति समीपं गच्छति इत्यर्थः। भगवतः सान्निध्यं प्राप्य तस्य श्रद्धया पूजां समर्पणं कुर्मः। यथा मार्कण्डेयः भवितुमर्हति, भक्तकन्नप्प भवितुमर्हति, प्रह्लादः भवितुमर्हति। ते सम्पूर्णश्रद्धया समर्पणं कृतवन्तः। तेन भगवान् शिवः भवतु, विष्णुः भवतु, तेषाम् अनुग्रहं कृतवन्तः। तथा यदि कोऽपि श्रद्धया भगवद्गीताम् उपैति, उपैति इत्युक्ते चेरुकोवडम् इति लौकिकार्थः। श्रद्धया तमेव अध्ययनं करोति, भगवद्गीतामेव अध्ययनं करोति, पठति, अवश्यं, नूनं शब्दस्य अर्थः अवश्यं, तं गीता अनुगृह्णाति, अनुग्रहं करोति। तां शरणं गतः कोऽपि जनः वैफल्यम् इति शब्दं न जानात्येव। ताम् इत्युक्ते अत्र भगवद्गीतां यः शरणं गच्छति सः जनः वैफल्यं, विफलम् इति शब्दस्य एव भावः वैफल्यं, फेल्यूर् इति आङ्ग्लशब्दः। वैफल्यम् इस् इक्वल् टु फेल्यूर्। वैफल्यम् इति शब्दमेव न जानाति सः, तथा अवश्यं सः विजयी भवति। अग्रे वदति सः अनिर्वचनीयम् आनन्दं परमां च शान्तिं प्राप्नोति। अनिर्वचनीयम् इत्युक्ते वर्णिंपलेनि, निर्वचनीयम् इत्युक्ते निर्वचनं कर्तुं शक्नुमः। एतत् एवमस्ति, उष्णमस्ति, एतत् शीतलमस्ति, एतत् मधुरमस्ति, एतत् तिक्तमस्ति, एतत् लवणमस्ति इति वर्णनं कर्तुं शक्नुमः। किन्तु परमां शान्तिम् अथवा परमम् आनन्दं प्राप्नुमः, तस्य अनिर्वचनीयता भवति, वर्णनं कर्तुं न शक्नुमः। तादृशम् आनन्दम् अथवा परमाम् उत्कृष्टां शान्तिं च प्राप्नोति। परन्तु इयं शक्तिः कदापि अश्रद्धधानस्य, अहङ्कारयुक्तस्य, पण्डितं मन्यस्य वा जनस्य न भवति। एतत् इत्युक्ते अनिर्वचनीय आनन्दप्राप्तिः वा परमशान्तिः वा तस्य जनस्य न भवति। कस्य? यः अश्रद्धधानः, श्रद्धारहितः, यः श्रद्धां न करोति, केवलं नाटकार्थं पुस्तकं गृहीत्वा अहं जानामि इति वा,
अहं सर्वं जानामि इति कथनेन वा अथवा केवलम् अलङ्काररूपेण भगवद्गीतां यः पठति तादृशस्य अथवा अहङ्कारयुक्तस्य जानाति सः सर्वं यथा दुर्योधनस्य विषये एकं वाक्यमस्ति जानामि धर्मं न च मे प्रवृत्तिः जानाम्यधर्मं न च मे निवृत्तिः धर्मः कः इति दुर्योधनः जानाति सः अहङ्कारेण वदति जानामि धर्मं किन्तु किं करोमि राजा अस्मि अतः अहम् एतस्मात् उपरि अस्मि इति भावनया कार्यं न करोति अहङ्कारकारणेन अहङ्कारयुक्तस्य पण्डितं मन्यः एषः शब्दः विशिष्टः अस्ति यः स्वयं पण्डितः नास्ति किन्तु स्वयम् आत्मानं किं चिन्तयति अहं పండితः अस्मि పండితుడు కానివాడు కూడా తనను తాను పండితుడుగా చెప్పుకునేవాడు అనుకునేవాడు ఇత్యర్థ పండితం మన్యః ఇది ఏకः एव शब्दः ఒకటే పదం అది పండితం మన్యః అస్య అర్థः కः ఆత్మానం పండితం మన్యతే తనను తానే పండితుడుగా విద్వాంసుడుగా చెప్పుకుంటాడు అనుకుంటాడు సాహ కారణం కిం అహంకారः అథ లోకే తాదృశः ద్వితీయः సమీపే కోపి నాసీత్ ఆ ఊరిలో ఇంకొకరు తెలిసిన వారు లేకపోవడం వల్ల తనని తానే పండితుడుగా అనుకుంటాడు తాదృశస్య జనస్య భగవద్గీత ద్వారా శాంతి ప్రాప్తి ఆనంద ప్రాప్తి వా న భవతి तादृशीं शक्तिं सः एव साधयति कीदृशीं शक्तिं अनिर्वचनीय आनन्दं प्राप्तिं परमां शान्तिं प्राप्तुं या शक्तिः अपेक्षते सा शक्तिः तां शक्तिं सः एव साधयति यः अचलया श्रद्धया चला श्रद्धा इत्युक्ते चञ्चलमेनदि अचला श्रद्धा इत्युक्ते स्थिरश्रद्धा अचलया तृतीया विभक्ति श्रद्धया एकाग्रचित्ततया च एताम् उपसेवते तामेव भगवद्गीतां यः सेवते सेवां करोति सदा अध्ययनं करोति तत्र उक्तविषयाणां पालनं करोति आचरणं करोति चिन्तनं करोति धारणं करोति सः परमानन्दं प्राप्तुं परमशान्तिं प्राप्तुं शक्तिं सम्पादयति तस्य कदापि दुःखं न भवति वैफल्यं यदा मां सर्वतः आवृणोति गान्धीमहोदयस्य वचनं वैफल्यं यदा अहं विफलः अस्मि मां परितः सर्वतः पुरतः पृष्ठतः वामतः दक्षिणतः सर्वत्र वैफल्यमेव अस्ति ఫెయిల్యూర్ ద్వారా ఆవృణోతి నా చుట్టూ పరాజయాలే నన్ను చుట్టుముట్టినప్పుడు ఇది శబ్దస్య ఆవృణోతి ఇది శబ్దస్య అర్థ చుట్టుముట్టడం వైఫల్యం యదా మాం సర్వతః ఆవృణోతి ఏకः अपि प्रकाशकिरणः न दृश्यते प्रकाशकिरणः इत्युक्ते मार्गः सर्वत्र अन्धकारः आगतः लघुदीपः अपि न दृश्यते तदा अहं गीतामातरम् उपगत्य आश्वस्तः भवामि एकवारं गीताम् उद्घाट्य पठामि चेत् समाधानम् अथवा मार्गः दृश्यते एतस्य वाक्यस्य भावः अस्ति यदा मम कृते कोऽपि मार्गः एव नास्ति सर्वतः कष्टं पराजयः दुःखम् अस्ति एकवारं भगवद्गीताम् उद्घाट्य पश्यामि तर्हि सर्वसमस्यानामपि मार्गः दृश्यते अहम् एतत् कर्तुं शक्नोमि इति धैर्यम् आगच्छति अहम् एतस्मात् पराजयात् जयं प्राप्तुं शक्नोमि इति धैर्यम् आगच्छति तेन अहम् आश्वस्तः इत्युक्ते समाधानं प्राप्तवान् भवामि तदा कुतश्चित् एकः वा श्लोकः नयनपथम् आगत्य समस्यागर्तपतितम् आकुलं च मां विकासयति जागृत्या पश्यन्तु वाक्यविन्यासं तदा कुतश्चित् एटो कोऽपि నుండి भगवद्गीतां 700 श्लोकाः सन्ति एवमेव दुःखे एकवारम् उद्घाट्य पश्यामि एकः श्लोकः नयनपथं కంటి కనుచూపు మేరలో ఇత్యర్థ నయనపథం ఇత్యుక్తే కనుచూపు ఎక్కడ పడితే అక్కడ అంటే కంటిలో పడుతుంది నయనపథం నేత్రేణ ద్రష్టుం శక్నోమి
సమస్యా గర్తః, గర్తः ఇత్యుక్తే గుంట, సమస్య ఏవ గర్తः. గుంటలంటే జీవితంలో గుంటలు ఎక్కడ ఉండవు, సమస్యలే మనకు గుంటల్లాగా ఉంటాయి. గొయ్యి గోతి అంటాం. సమస్యాగర్తే పతితః యః సహ సమస్యాగర్తపతితః. అహం సమస్యాగర్తపతితః మాం ఆకులం, ఆకులం ఇత్యుక్తే దుఃఖినం అథవా ఉద్విగ్నం, మాం వికాసయతి, మార్గం దర్శయతి భగవద్గీత. జీవితే బాహ్య సమస్యాభిः పరిక్లాంతే సత్యపి మయి ఏకోపి వ్రణः न దృశ్యతే యద్ తత్ర కారణం భగవద్గీత ఏవ. బాహ్య సమస్యాభిः యథా ఖడ్గేన దండేన वा ताडनं भवति, अस्माकं शरीरे व्रणं भवति. मानसिक समस्या कारणेन मनसि व्रणाः भवन्ति. जीवने बाह्य समस्याभिः परिक्लान्तः अस्मि, खिन्नः अस्मि, दुःखितः अस्मि, तथापि मयि एकः अपि व्रणः न दृश्यते. नाम एकवारं वयं पराजिताः भवामः अथवा केनचित् कारणेन दुःखिनः भवामः, बन्धुकारणेन वा मित्रकारणेन वा. यथा दण्डेन ताडनं भवति, दृश्यते रक्तवर्णः, किन्तु मनसि यः दुःखं करोति तद् बहिः न दृश्यते, आन्तरिकव्रणाः भवन्ति, तद् न दृश्यते इति गान्धिमहोदय वदति. बहुविधसमस्यासु अहं पीडितः अस्मि, तथापि मयि एकः अपि व्रणः नास्ति. तत्र कारणं गीता. यथा व्रणः आगतः वयम् औषधं लेपयामः, व्रणः दूरीभवति. समस्या आगता, गीतां पठामि, सा समस्या दूरीभवति. नाम औषधं मानसिकव्रणानाम् औषधमस्ति भगवद्गीता. कष्टमागतं कदाचित् अनुजः एव आगत्य अस्मान् वञ्चयति, तदा गीतायाः एकं श्लोकं पश्यामः, कर्मसिद्धान्तः भवति, भक्तिसिद्धान्तः भवति, सर्वेपि मम बान्धवाः एव, किन्तु कृष्णः वदति भवान् भवतः कार्यं करोतु. तर्हि अस्माकं भवत्येव. यदा सर्वेपि अस्मान् वञ्चयन्ति, सर्वत्र वयं दुःखम् अनुभवामः, तर्हि वदति स्थितप्रज्ञस्य का भाषा इत्युक्ते शीतोष्णसुखदुःखेषु समस्सङ्गः विवर्जितः. सुखे दुःखे सर्वत्रापि यः समानः भवति सः पण्डितः भवति. सर्वत्र विजयः आगतः, अहङ्कारः उपरि आगच्छति, अनन्तरम् अस्माकं पतनं भवति. तदा गीतां पश्यामः चेत् शीतोष्णसुखदुःखेषु तत्रैव वदति, दुःखे यदा भवान् स्थिरः भवति, सुखे अपि स्थिरः भवतु, कूर्दनं न करोतु इत्यादिकम् अस्मान् नियन्त्रणमपि करोति, दुःखात् अस्मान् अग्रे आनयत्यपि भगवद्गीता. एवं भगवद्गीता अस्माकं मानसिकव्रणानां, सुखस्य वा दुःखस्य वा, समस्यानां वा समाधानानां वा सर्वेषामपि औषधवत् कार्यं कृत्वा अस्मान् विजयं प्रति नयति. विजये सत्यपि अहङ्कारं दूरीकरोति, सर्वान् समानतया पश्यतु इत्यपि बोधयति. नाम सर्वविधसमस्यासु अस्मान् अग्रे नेतुम् उपकारकमस्ति भगवद्गीता. अतः वयम् अपि भगवद्गीता मातरम् उपासामहै, वयं सर्वे उपासनां कुर्मः इति पाठस्य सारः अस्ति. अत्र कस्यापि सन्देहः अस्ति? महोदय परिक्लान्ते इत्युक्ते महोदय किं परिक्लान्ते? పరిక్లాంతి అంటే వాటిల్లో పడి బాధలు అనిపిస్తున్నప్పుడు ఇత్యర్థం. ప్రసాద్ महोदय मातृदेवो भव इत्यत्र मातृदेवः पदस्य विग्रहवाक्यं माता देवः अथवा माता देवी यस्य यस्य जनस्य माता एव देवी अस्ति सः मातृदेवः इति बहुव्रीहि समासः. पिता देवः यस्य माता देवी यस्य सः मातृदेवः एव. पिता देवः यस्य सः पितृदेवः. आचार्यः एव देवः यस्य सः आचार्यदेवः. एवं तत्र बहुव्रीहि समासः स्वीकरणीयः. धन्यवादः महोदय.
अत्र मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव, अतिथिदेवो भव, सर्वत्रापि बहुव्रीहिसमासः इत्युक्ते यस्य देवी नाम देवतुल्यः माता अस्ति सः मातृदेवः, यस्य पिता देवतुल्यः अस्ति सः पितृदेवः, जनः తండ్రి కాదు, తల్లిని దైవముగా కొలిచేటువంటి వ్యక్తి ఇత్యర్థः. మహోదయ, ఆశ్వస్తః అంటే అది ఏం ప్రయోగం మహోదయ? తవత్త అది తా ప్రత్యయమా? త ప్రత్యయः. తా ప్రత్యయం. గతః లిఖితः एव ఆశ్వస్తः. ఆయుధ ఉపసర్గः ప్లస్ శ్వస్ ప్లస్ త. ఆశ్వస్తవాన్ ఇది తవతు ప్రత్యయः, ఆశ్వస్తः ఇది క్త ప్రత్యయः అంటే సమాధానము పొందినవాడు. మహోదయ, ప్రౌఢాః సంస్కృతశ్చ అన్నప్పుడు అర్థం ఏం తీసుకోవాలి? ప్రౌఢాः ఇత్యుక్తే प्रौढवयस्कः वयसा भवति तथा, नाम 18+ यदा भवन्ति अथवा 21+ भवन्ति तदा जनाः प्रौढाः भवन्ति. यथा इदानीम् आधुनिक राज्याङ्गदृष्ट्या 21 इयर्स् अनन्तरं ते सर्वेपि मैनर्तः मेजर्स् भवन्ति खलु, तादृशस्थितिः प्रौढाः. वयसा एतेषां परिपक्वबुद्धिः ये भवन्ति ते प्रौढाः. वस्तुतः प्रौढशब्दस्य अर्थः मानसिकरूपेण ये विकसिताः सन्ति ते प्रौढाः. मेच्यूर्ड् इति आङ्ग्लशब्दस्य अर्थः प्रौढः इत्यर्थः. गायत्री महोदय वदतु. ఆశ్వస్తః అంటే సమాధానం పొందినవాడు, ఆశ్వాసం ఇచ్చాడు అంటాం కదా తెలుగు భాషయ. ఆశ్వాసం అంటే సమాధానం పొందినవాడు. अन्यः कोऽपि प्रश्नः अस्ति? महोदय, 78 పేజీలో ఉమేషः పుస్తకం దదాతి వచ్చినప్పుడు చతుర్థి వాడాల మహోదయ, తృతీయ వాడవచ్చా? अत्र ददाति इत्यत्र कस्मै पुस्तकं ददाति तत्र चतुर्थी. उमेशः पुस्तकं ददाति, उमेशः मित्राय पुस्तकं ददाति तत्र चतुर्थी. किन्तु पिता किं करोति? पुत्रेण पुस्तकं मित्राय दापयति. अत्र उमेशः ददाति, उमेशः मध्यमार्गः अस्ति. उमेशुनि चेत पुस्तकम् इप्पिस्ताडु. अत्र तृतीया एव भवति अत्र वाक्ये. चतुर्थी कस्य भवति? यः स्वीकरोति. अत्र पिता उमेशः ददाति, पिता दापयति. अत्र स्वीकर्ता कोऽपि नास्ति. यः स्वीकर्ता अस्ति तस्य चतुर्थी. धन्यवादः. इदानीं गुरोः स्थानम् इति पाठः. एतावत्पर्यन्तं वयं मम माता देवता इत्यत्र निच पाठं प्रथमं पठितवन्तः. इदानीम् अत्र द्वितीयं पाठं पठामः. पाठद्वयं किमर्थम् इत्यत्र उदाहरणानि एकवारं यथा भगिनी पृष्टवती तत्रैव पश्यन्तु. प्रथमवाक्यं किं? वृक्षात् फलं पतति. सम्यक्. तत्र सः वृक्षात् फलं पातयति. प्रथमवाक्ये फलं किमस्ति? कर्तृपदं. सत्यं वा? आं महोदय. द्वितीयवाक्ये कर्म. का विभक्तिः अस्ति? द्वितीया. द्वितीयम् उदाहरणं पश्यन्तु. उमेशः पुस्तकं ददाति, पिता पुस्तकं दापयति. अत्र उमेशस्य का विभक्तिः भवति? एकवचनं. न, उमेशः का विभक्तिः? प्रथमा विभक्ति. उमेशः प्रथमा विभक्ति. तत्र निच् प्रत्ययेन तृतीया अस्ति. पश्यन्तु. पिता उमेशेन पुस्तकं दापयति. उमेशद्वारा इति वाक्यार्थः भवति. अग्रे पश्यन्तु. तृतीयमपि वाक्यं पश्यन्तु. राकेशः कार्यं करोति, पिता राकेशेन कार्यं कारयति. पश्यन्तु. पञ्चमं वाक्यं पुनः पश्यन्तु एकवारम्. अश्वौ रथं वहतः, सारथिः अश्वौ रथं वाहयति. अत्र अश्वशब्दः
प्रथमवाक्ये कर्तृपदं प्रथमायाम् अस्ति द्विवचने, द्वितीयवाक्ये द्वितीयविभक्ति द्विवचने। द्वितीयाविभक्तिः अस्ति। पश्यन्तु, प्रथमवाक्ये वृक्षात् फलं पतति इत्यत्र फलं कर्तृपदं, निच् वाक्ये द्वितीयाविभक्तो अभवत्। कर्मपदम्। तृतीयवाक्ये राकेशः कार्यं करोति इत्यत्र कर्तृपदं राकेशः, निच् वाक्ये राकेशेन इति तृतीया जाता। अश्वौ रथं वहतः इत्यत्र अश्वौ कर्तृपदं प्रथमायाम् अस्ति, वाहयति इत्यत्र अश्वौ द्वितीयायां जातं। गणेशः महाभारतं लिखति इत्यत्र व्यासः गणेशेन लेखयति इति तृतीयायाम् अस्ति। पश्यतु, नाम सामान्यवाक्ये कर्तृपदं, निच् वाक्ये क्वचित् द्वितीयां प्राप्नोति, कुत्रचित् तृतीयां प्राप्नोति। नाम द्वितीयापि अस्ति, तृतीयापि अस्ति। कुत्र द्वितीया कुत्र तृतीया इति सन्देहः भवति। तर्हि एषः पाठः, यथा भगिनी पृष्टवत्येव, ददाति इत्यत्र चतुर्थी भवेद्वा द्वितीया भवेद्वा इति, तत्र द्वितीया कुत्र तृतीया कुत्र। नाम सामान्यवाक्ये कर्तृपदं निच् वाक्ये क्वचित् द्वितीयां प्राप्नोति, क्वचित् तृतीयां च प्राप्नोति। सा व्यवस्था अनेन पाठेन अस्माभिः पठनीया अस्ति अग्रे। कः पाठः? गुरोः स्थानम्। अत्र सः विषयः आगच्छति। एतां कथां पठत। अद्य प्रथमं कथां पठामः। सौपर्णिका नदी। वदतु महोदय। गर्तपतितः विग्रहवाक्यं कथं भवति? समस्या एव गर्तः, समस्या गर्तः, समस्या अनेटुवंटिदे गोय्यि इति एकः समासः। तत्र अवधारणापूर्वपद कर्मधारय समस्या एव गर्तः, समस्या गर्ते पतितः यः, तस्मिन् गर्ते यः पतितवान् अस्ति सः समस्यागर्तपतितः इति। भवान् पुरा अपि उक्तवान् एवं। मम सन्देहः, श्रित अतीत पतित गत अत्यस्य प्राप्त श्लोकमस्ति, तत्र वयं पठितवन्तः गर्तं पतितः गर्तपतितः इति। किं स्वीकरणीयम्? द्वितीया तत्पुरुष समासः अस्ति, तत्र तथा विग्रहवाक्यम्। अत्र द्वितीया तत्पुरुष समासः नास्ति। समस्या एव गर्तः, समस्यागर्तः, समस्यागर्ते यः पतितः सः समस्यागर्तपतितः इति तत्र सप्तमी तत्पुरुषः आगच्छति। भिन्नः समासः, द्वितीया तत्पुरुष समासः नास्ति अत्र। सप्तमी तत्पुरुषः वा? आम् आम्, धन्यवादः। इदानीं सौपर्णिका नदीतीरे किञ्चन प्राचीनं गुरुकुलम् आसीत्। जागरूकतया वाक्ये कथा सरला अस्ति। निच् वाक्यं यत्र अस्ति तत्र कथं वाक्यरचना जाता अस्ति जागरूकतया पश्यन्तु। सौपर्णिका नदीतीरे किञ्चन प्राचीनं गुरुकुलम् आसीत्। तत्र कश्चन वयसा ज्ञानेन च वृद्धः गुरुः छात्रान् शास्त्राणि अध्यापयति स्म। शास्त्रज्ञानेन सह अलौकिकज्ञानमपि भवतु इति धिया सः छात्रान् नानाप्रदेशान् सञ्चारयति स्म। तान् कन्दमूलकाष्ठादीनां सङ्ग्रहणाय वनं गमयति स्म। प्रतिदिनं गुरुकुले शताधिकछात्रान् भोजयति स्म। सः गुरुः कदाचित् तीव्रेण अनारोग्येण सम्पीडितः अभूत्। गुरुः अचिरादेव मरिष्यति इति छात्राः अवागच्छति इति वाक्पदस्य भूतकाले अवागच्छन्। यदि गुरुः कीर्तिशेषः भविष्यति तर्हि अस्मान् को वा त्रायते, को वा रक्षति इति वाक्यस्य भावः। इति विचिन्त्य दुःखितमनसः ते गुरुम् उपसृत्य, गुरोः समीपं गत्वा, उपसरति इति वाक्यस्य
ल्यप् इत्थम् अवदन् गुरो भवतः अभावे अस्मान् को वा उद्धरति को वा शास्त्राणि उपदिशति इति गुरुः मन्दम् उत्थाय एकेन हस्तेन कमण्डलम् अपरेण च दण्डं गृहीत्वा नद्यभिमुखं नद्याः अभिमुखं नदीवैपु इत्यर्थे अभिमुखम् इति शब्दस्य प्रयोगः नद्यभिमुखं गुर्वभिमुखं छात्राभिमुखं वैपु इत्यर्थे नाम नदी अभिमुखीकृत्य इत्यर्थः नदीवैपुना विद्यार्थुला वैपु इति वाक्यप्रयोगस्य अत्र उदाहरणम् एवं सर्वत्र कर्तुं वयं शक्नुमः देवाभिमुखम् उपविशामि మందిరాభిముఖం మమ గృహమసి అంటే మందిరానికి ఎదురుగా ఇత్యర్థి మహోదయ అవదతు భగిని ఇది అవ్యయీభావ సమాసం అనుకోవచ్చు ఆమామామాం సత్యం సత్యం అభిముఖం అచలత్ శిష్యాः తం అన్వసరన్ సర్వే నదీతీరం ప్రాప్నువన్ తత్ర ఉపవిష్టः గురుः కంచన శిష్యం ఆహూయ కమండలం च प्रदाय नदीजलम् आनय इत्यादिशत् शिष्यः आज्ञानुगुणं कमण्डलं जलेन पूरयित्वा प्रत्यर्पितवान् गृहीतकमण्डलुः गुरुः शिष्यान् क्रमेण आगन्तुम् असूचयत् क्रमशः आगच्छतु क्रमशः पङ्क्तिशः आगच्छन्तु ततः उपविष्टान् छात्रान् कमण्डलौ विद्यमानं जलं किञ्चित् किञ्चित् अपाययत् तज्जलं छात्राः पवित्रं तीर्थमिति मत्वा अपिबन् यदा सर्वेपि शिष्याः जलम् अपिबन् तदा कमण्डलुः रिक्तः अभूत् तदा गुरुः अपरं शिष्यं समाह्वयत् तेन पुनरपि जलम् आनाययत् अत्र पश्यन्तु तेन अत्र का विभक्तिः अस्ति तृतीया पूर्वतनवाक्येषु सर्वत्र छात्रान् शिष्यान् इत्यत्र द्वितीया अस्ति अत्र तृतीया अस्ति सर्वेभ्यः पुनरपि जलं वितीर्णवान् पुनः दत्तवान् अधुनापि शिष्याः यथा पूर्वं जलं श्रद्धया पीतवन्तः जलं वितीर्य समन्दहासं गुरुः अवदत् सम्प्रति गुरोः स्थानं किम् इति ज्ञातं खलु अग्रे भवद्भिः किं कर्तव्यम् इति अवगतं खलु इति गुरोः वचनं शिष्याणां विचित्रम् अवभासत गुरुः किं कृतवान् प्रथमवारम् एकवारं जलं दत्तवान् पुनः जलमानयतु इति उक्तवान् पुनः जलं दत्तवान् किन्तु शिष्याः किं कृतवन्तः प्रथमवारमपि श्रद्धया पीतवन्तः द्वितीयपर्यायमपि श्रद्धया पीतवन्तः अस्तु भवतां मार्गदर्शनं समाप्तम् इति वदति किं मार्गदर्शनं कृतं किमपि न अवगतवन्तः छात्राः तदा गुरोः वचनं शिष्याणां विचित्रम् इव अभासत किमपि न उक्तवान् तीर्थं दत्त्वा ज्ञानं प्राप्तं वा इति पृच्छति किम् अतः वदति नैव वयं किमपि न ज्ञातवन्तः इति शिरः अकम्पयन् अड्डङ्ग तलौपेर् तदा गुरुः प्रहसन् हसन् अवदत् अयि प्रियशिष्याः मया एतावन्ति दिनानि तदेव कार्यं कृतं यदद्य कृतं वर्तते अद्यपर्यन्तम् अहं यत् कृतवान् अद्यापि तदेव कृतवान् ह्यः सायङ्कालपर्यन्तं प्रतिदिनं यत् कुर्वन् अस्मि अद्यापि तदेव कृतवान् किं ज्ञाननदी भवतां पुरतः प्रवहन्ती अस्ति नदी भवतां पुरतः अस्ति भोः तदेव जलं दत्तवान् नूतनं किमपि न दत्तवान् किं नद्याः जलं किञ्चित् दत्तवान् तत्र किं मन्त्रशक्तिः वा तन्त्रशक्तिः वा किमपि नास्ति तदेव जलम् आनीतवान् दत्तवान् भवन्तः पीतवन्तः किन्तु भवन्तः किं चिन्तयन्ति कमण्डलु जले बहु ज्ञानमस्ति बहु पवित्रता अस्ति इति चिन्तयन्तः सन्ति किन्तु जलं किं करोति जलस्य लक्षणं पिपासा निवारणं तत् कमण्डलु जलेनापि भवति नदीजलेनापि भवति किन्तु कमण्डलु जले किञ्चित् जलं भवति ज्ञाननदीजले अधिका नदी अस्ति ततः आनीय अहं किञ्चित् ददामि अहं माध्यमरूपेण किञ्चित् यच्छन् अस्मि किन्तु ज्ञानं तु कमण्डलो नास्ति नदीजले अस्ति इति सः वदति अहम् इमं लघुकमण्डलं ज्ञाननदीजलेन पूरितवान्
मम जीवने इत्यर्थः कमण्डल इत्युक्ते मम जीवनमिति किञ्चित् ददामि भवन्तः पिबन्तः सन्ति अहं सर्वान् पाययामि स्म भवन्तः श्रद्धया तत् पिबन्ति उत्तमं किन्तु इतः परम् अहं न पाययामि अहं श्वः गच्छामि इतः भवद्भिः किं करणीयं यदा पिपासा भवति ज्ञानम् आवश्यकं नद्यां पतित्वा जलं पातव्यं नदी कुत्र अस्ति इति अन्वेष्टव्यं पिपासा निवारण ज्ञानपिपासायाः निवारणार्थं जलं कुत्र अस्ति इति अन्वेष्टव्यं भवद्भिः इतः परं न अहम् अस्मिन् लोके भविष्यामि अस्मान् को वा परित्रायते इति भवन्तः अधुना पृच्छन्तः सन्ति न कापि चिन्ता करणीया यथा भवतां पुरतः एव ज्ञाननदी प्रवहन्ती वर्तते लोके अहं न भविष्यामि नापि मे कमण्डलुः भविष्यति तथापि भवन्तः स्वयमेव साक्षात् ज्ञाननदीतः यथेच्छं जलं स्वीकर्तुं क्षमन्ते अतः वृथा दुःखेन कालहरणं मा कुर्वन्तु ज्ञानार्जनं कुर्वन्तु अत्र गुरुः ददाति भवन्तः पिबन्तः सन्ति आजीवनं कोऽपि अस्माकं कृते जलं न ददाति बाल्यकाले माता जलं पाययति किञ्चित् ज्येष्ठाः भवामः कश्चन आगत्य जलं ददाति अस्माकं पिपासा निवारणं करोति किन्तु आजीवनं पिपासा निवारणम् अन्यः करोति इति अपेक्षा न करणीया इत्युक्ते मरणपर्यन्तमपि अस्माकं जलं कोऽपि न पाययति स्वयं जलम् अन्विष्य पातव्यम् अस्माकं ज्ञानस्यापि पिपासा अस्ति सा पिपासा किञ्चित् कालपर्यन्तमेव मार्गदर्शनं करोति गुरुः किन्तु मार्गान्वेषणं स्वयं करणीयमस्ति ज्ञानं लोके सर्वत्र अस्ति तस्य अन्वेषणं स्वयं करणीयम् अहं केवलं कमण्डलुना किञ्चित् जलं ददामि किन्तु एतत् जीवनस्य पर्याप्तं न भवति ज्ञाननदीतः अपेक्षितज्ञानं प्राप्तव्यमस्ति तत् स्वयम् अन्यः कोऽपि ददाति इति न चिन्तनीयं स्वयं पठनीयं स्वयम् अन्वेष्टव्यं स्वयं श्रद्धया ज्ञानं प्राप्तव्यमस्ति सः वदति अतः वृथा दुःखेन कालहरणं मा कुर्वन्तु ज्ञानार्जने प्रवृत्ताः भवन्तु श्रेयोस्तु इति ज्ञानार्जनार्थं भवन्तः प्रयत्नरताः भवन्तु ज्ञानं तु कमण्डलौ नास्ति कमण्डले एकं साधनमस्ति यथा गुरुः ज्ञानं ददाति किन्तु तदेव ज्ञानं सम्पूर्णजीवनस्य पिपासां निवारयति इति न अस्माकं जीवनस्य पिपासां लोके भिन्नभिन्नमार्गेषु भवति तस्य अर्जनकार्यम् अस्माकं कार्यम् इति वदति गुरोः वचनेन शिष्याः प्रमुदिताः अग्रे ज्ञानार्जनार्थं गतवन्तः इति यथा पञ्चमी कक्षापर्यन्तं 5-6 अध्यापकाः अस्मान् पाठितवन्तः अग्रे इतोपि अन्य अध्यापकाः पाठितवन्तः गुरुः परिवर्तते केवलं गुरुमुखादेव वयं न पठामः लोकं दृष्ट्वा पठामः मातरं दृष्ट्वा पठामः पितरं दृष्ट्वा पठामः अन्यान् सर्वान् दृष्ट्वा वयं ज्ञानं प्राप्नुवन्तः भवामः तथा ज्ञानार्जनं नदीजलतः प्राप्तव्यं केवलं कमण्डलौ जलमस्ति इति न चिन्तनीयम् इति गुरोः बोधः एतावता कोऽपि प्रश्नः चेत् वदन्तु कथा बहु समीचीनमस्ति सम्यक् प्रश्नः अस्ति कस्यापि सम्प्रति गुरु अधुना इप्पुडु इत्यर्थः गुरु इत्युक्ते हे गुरु इति सम्बोधनम् अन्यः प्रश्नः చదివిన తర్వాత తెలుస్తుంది మహోదయ రేపు క్లాస్లో చెప్తాము एकवारं पठन्तु शब्दशः वाक्यशः यदि कुत्रापि सन्देहः स्यात् अग्रिमकक्षायां पुनः मङ्गलवासरे वयं मिलामः अत्र प्रश्नाः सन्ति एतेषां प्रश्नानाम् उत्तरं लिखता इति तत् प्रायः यावच्छक्ति भवन्तः अभ्यासं कृत्वा आगच्छन्तु अनन्तरं वयं पश्यामः अद्य अत्र कक्षां समापयामः शान्तिमन्त्रेण कक्षा समाप्ता भवति सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः
ధన్యవాదాः ధన్యవాదాలు. నమస్కారం.